सहस्रेषु पुण्यमष्टोत्तरं शतम् येन श्रियमवाप्नोति कोटिजन्मकल्पितः। गुरुवारे शतं जीवान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेरयोगोचरे। दारिद्र्यमोचनं नाम स्तोत्रमम्बाफलं शतम् येन श्रियमवाप्नोति कोटिजन्मकल्पितः। प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये फलस्तुतितये देवी सर्वाभरणभूषिता। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैवरूपरूपाय विष्णवे सर्वविष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिर।